Okay. After you will continue. Unmute பண்ணுங்க. Yeah. Okay. गोविंद नाम संकीर्तनम गोविंदा गोविंदा दशकम 94 शुद्धा निष्काम धर्मैः प्रबल गुरुगिरा तत्स्वरूपं परं ते शुद्धं देहेन्द्रियादि व्यपगतमखिल व्याप्तमावेदयन्ति नानास्वस्थौल्यकास्यादितु गुणजवपुस्सङ्गतोऽध्यासितं ते वन्नेतारो प्रभेदे शिवमहदनुता दीप्तिता शान्ततादि आचार्याख्याधरद्धारणितमनुमिलद्युष्यरूपोत्तराणि आवेदोद्घाटितेन स्फुटतरपरिबोधाग्निना दह्यमाने कर्माणि वासना तत्कृततनुभुवन भ्रान्तिकान्तारपूरे साह्याभावेन वेद्या विरते त्वन्मयी खल्ववस्था एवं त्वत्प्राप्तिदोऽन्यो न हि खलु निखिल क्लेशहानेरुपायो नैकान्तात्यन्तिकास्ते कृतिपदगतटाट्पुण्य षट्कर्मयोगाः दुर्वैगल्यैरगल्याम् अभिनिगमपथा तत्फलान्यप्यवाप्ता मत्ता त्वां विस्मरन्तः प्रगजति पतने यान्त्यनन्तान् विषादान् त्वल्लोकादन्यलोकः त्वनुभयरहितो यत्परार्थद्वयान्ते त्वत्थितः सत्यलोके विनक्तवसति पद्मभू पद्मनाभा एवं भावे त्वधर्मार्जितबहुतमसां काकथानारकाणां तन्मे त्वं चिन्तिबन्धं वरदकृपणबन्धो कृपापूरसिन्धो याथार्थ्यात्मन्मयस्यैव हि मम न विभो वस्तुतो बन्धुमोक्षौ मायाविद्यातनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौ तौ बद्धे जीवद्विमुक्तिं गतवती च पिता तावती तावदेको भुङ्क्ते देहद्रुमस्थो विषयफलरसान्नापरो निर्व्यथात्मा जीवन्मुक्तत्वमेवं विधमिति वचसा किं फलं दूरदूरे तन्नामाशुद्धबुद्धेर्न च लघु मनसः चोदनं भक्तितोऽन्यत् तन्मे विष्णो कृतीष्ठाः त्वयि कृतसकलप्रार्पणं भक्तिभारं येन स्यां मंशुगिन्ते गुरुभजनमिलत्वत्प्रबोधत्वदात्मा शब्दब्रह्मण्यपीह प्रयतितमनसः त्वां न जानन्ति केचित् कष्टं वन्ध्यश्रमास्ते चिरतिरमिह गां विप्रदे निःप्रसूतिम् यस्यां विश्वाभिरामा सकलमलहरा दिव्यशीलावताराः सच्चित्सान्द्रं च रूपं कवन निगदितं तां न वाचं प्रियासं यो यावान् यादृशो वा त्वमिति किमपि नैवावघट्टामि भूमन् एवं चानन्यभावः त्वदनुभजनमेवाद्विये जैक्यवैरिन् त्वल्लिङ्गानां त्वदङ्घ्रिप्रियजनसदसां दर्शनस्पर्शनादीं भूयान्मे त्वत्प्रपूजानतिनुति गुणकर्मानुकीर्त्यादरोऽपि यच्चल्लभ्येत तत्तव समुपहृतं देवदासोऽस्मि देहं त्वद्गेहोन्मार्जनाद्यं भवतु मम मुहुः कर्म निर्मायमेव सूर्याग्निब्राह्मणात्मादिषु लसितचतुर्बाहुमाराधये त्वां त्वत्प्रेमार्द्रस्वरूपो मम सततमभिष्यन्ददा भक्तियोगः ऐक्यं ते दानहोमव्रतनियमतपसाङ्ख्ययोगर्दुरापं त्वत्सङ्गेनैव गोप्यः किल सुकृतितमां प्राप्पुरानन्दसान्द्रं भक्तेष्वन्येषु भूयः त्वपि बहुमनुषे भक्तिमेव त्वमासां तन्मे त्वद्भक्तिमेव हृदय हरगदान् कृष्णवादालयेश नारायणाखिल गुरु भगवन् नमस्ते
नमः अते लोकाः समस्ताः सुखिनो भवन्तु अते हेलो हेलो मामा अते 93 விட்டு போயிருக்கு. ஓ 93 சொல்லிட்டியா? இல்ல சொல்லிடல. ओके सो 93 कहिए 95 बोला मैंने. ओके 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 दशकं 93 बन्धु स्नेहं विजय्यां तव हि करुणयां त्वय्युपावेशितात्मा सर्वं त्यक्त्वा चरेयं सकलमपि जगद्वीक्ष्य मायाविलासं नानात्वात् भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा व्यासेनो वा कथं तौ त्वयि निहितमते गीतवैषम्यबुद्धेः क्षुतृष्णालोपमात्रे सततकृतधियो जन्तवः सत्यनन्तादे तेभ्यो विज्ञानवत्वात् पुरुष इह वरस्तज्जनिर्दुर्लभैव तत्राप्यात्मात्मनः स्यात् सुहृदपि चरिपुर्यस्वयिन्यस्तचेताः पापोच्चित्तेरुपायं स्मरति स हि सुहृत्स्वात्मवैरी ततोऽन्यः त्वत्कारुण्ये प्रवृत्ते कैव न हि गुरुर्लोकवृत्तेऽपि भूमन् सर्वाक्रान्तापि भूमिः न हि चलति ततस्तत्क्षमां शिक्षयेयम् गृह्णीयामीश तत्तद्विषयपरिचयेऽप्यप्रदत्तिं समीरात् व्याप्तस्वञ्जात्मनो मे गगनगुरुवशात् पातु निर्लेपता च स्वच्छस्यां पावनोऽहम् मधुर उदकवद् मन्निवन्मास्म गृह्णाम् सर्वान्हीनोऽपि दोषं तरुषु तमिव मां सर्वभूतेष्ववेयाम् पुष्टिर्नष्टे कलानां शशिन इव तनोर्नात्मनोऽस्तीति वेद्याम् तोया दिव्यस्तमार्ताण्डवदपि च तनुष्वेकतां त्वत्प्रसादात् स्नेहाद्याधास्तपुत्रं व्यसनभृतकपोदायितो मास्म भूमम् प्राप्तं प्राश्नन् सहेय सुतमपि च युवत् सिन्धुवत्यामगाधः मापप्तं योषिदादौ शिखिनिशलभवत् भृङ्गवत्सारभागे भूयासं किन्तु तद्वस्तनचयनवशात् आहमीश प्रणेशम् मा बध्यासं तरुण्या गज इव वशया नार्जयेयं धनौघम् हर्तान्यस्तं हि माध्वी हर इव मृगवन् मामुहं ग्राम्यगीतैः नात्यागच्छेय भोज्ये च शैव बडिके पिङ्गळावन्निराशः तुभ्यां कर्तव्ययोगात् पुररयिव विभो कामिषोऽन्यैर्न हन्यैः स्वर्गे यत्यक्तमानः सुखमतिशिशुबन्धिसहायश्चरेयम् कन्याया एकशेषो वलयैव विभो वर्धितान्योन्यघोषः त्वच्चित्तो नावबुद्ध्यै परमिषुहृदि वक्ष्मावृतायानघोषम् देहेष्वन्यप्रणीते त्वयिरिवन्निवसान्युत्तिरोर्मन्दिरेषु त्वय्येव त्वत्कृतं त्वं क्षपयसि जगदेत्योर्ननाभात् प्रतीयाम् त्वच्चिन्ता त्वत्स्वरूपं कुरुत इति दृढं शिक्षये पेशकारात् विद्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं दत्ते सञ्चिन्त्यमानो मम तु बहुदुजाम् विदितोऽयं विशेषात् देहि मे देहमोहं त्यज पवनपुराधीश यत्प्रेम हेतोः देहे विद्ये कलत्रादिषु विवशताः त्वत्पदं विस्मरन्ति सोऽयं वन्येषु नो वा परमिह परतः साम्प्रतञ्जाक्षिकर्णस्वजिह्वाद्याभिगर्ज यवशमतयितः कोऽपि न त्वत्पदाब्जे दुर्वारो देहमोहो यदि पुनरधुना तर्हि निश्चेषरोगान् हत्वा भक्तिं दृढेषां कुरु तव पदपङ्केरुहे पङ्कजाक्षां नूनं नाना भवान्ते समधिगतमिमं मुक्तिदं विप्रदेहं क्षुद्र
विषयरते पाहि मां मारुतेशाम् नारायणाखिलगुरो भगवन् नमस्ते श्रीहरये नमः लोकाः समस्ताः सुखिनो भवन्तु दशकं 95 आदौ हैरण्यगर्भे तनुमविकिल जीवात्मिकामास्थिता स्वं जीवत्वं प्राप्य माया गुणगणखचितो वर्तते विश्वयोने तत्रोद्वृत्तेन तत्त्वेन तु गुणयुगलं भक्तिभावं गतेन चित्वा तत्त्वं च हित्वा पुनरनुपयितो वर्तिता हे त्वमेव तत्त्वोन्मेषात् कदाचित् खलु विषयरते दोषबोधेऽपि भूमन् भूयोऽप्येषु प्रवृत्तिः सतमसि रजसि प्रोत्थते दुर्निवारा चित्तं तावत् गुणाश्च ग्रथितमिह विधस्तानि सर्वाणि रोद्धुं तुल्ये त्वय्येकभक्ते शरणमिति भवान् हंसरूपी न्यगादीत् सन्ति श्रेयांसि भूयांस्यपि रुचिभिदया कर्मिणां निर्मितानि क्षुद्रानन्दाश्च शान्ता बहुविधगतयः कृष्णतेभ्यो भवेयुः त्वञ्जाजज्ञातसङ्ख्ये ननु महिततमां श्रेयसां भक्तिमेकां त्वद्भक्त्यानन्ततुल्यः खलु विषयजुषां सम्मदस्येन वा स्यात् त्वद्भक्त्या दुष्टबुद्धेः सुखमिह चरतो विद्युदाजस्य जाताः सर्वास्यु सौख्यमय्यः सलिलकुहरगस्येव तोयैकमय्यः तोयं खल्विन्द्रलोकं कमलजभवनं योगसिद्धिश्च हृद्याः नाकाङ्क्षत्येतदास्तां स्वयमनुपतिते मोक्षसौख्यैप्यनीहः त्वद्भक्तो बाध्यमानोऽपि च विषयरसैः इन्द्रियाशान्तिहेतोः भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः सप्तार्चिर्दीपितार्चिर्दहति किल यथा भूरिदारो प्रपञ्चम् त्वद्भक्त्योगे तदैव प्रदहति दुरितं दुर्मदस्वेन्द्रियाणाम् चित्तार्द्रीवावमुच्चैः वपुषि च पुलकं हर्षबाष्पञ्जहित्वा चित्तं शुद्धेत् कथं वा किमु बहुतमसां विद्यया वीतभक्तेः त्वद्गाथा स्वादसिद्धाञ्जन सततमरीमृध्यमानो यमात्मा चक्षुर्वत्तत्त्वसूक्ष्मं भजति न तु तथाभ्यस्तया तर्ककोट्याम् ध्यानं ते शीलयेयं समतनुसुखबद्धासनो नासिकाग्रन्यस्ताक्षः पूरकाद्यैर्चित्तपवनपदश्चित्तभस्मस्ववाञ्छम् ऊर्ध्वाग्रं भावयित्वा रविविदुषिखिनः संविचिन्त्योपरिष्टाः तत्र सम्भावये त्वां सजलजलधर श्यामलं कोमलाङ्गम् आनीलश्लिग्नकेशं ज्वलितमकरसत्कुण्डलं मन्दहासस्यन्तार्द्रं कौस्तुभश्रीपरिगतवनमालोरुहाराभिरामं सुबाहुं मृदुलसदुदरं काञ्चनच्छायशेलं चारुस्निग्धोरुमम्भोरुहचरितपदं भावयेऽहं भवन्तम् सर्वाङ्गेष्वङ्गरङ्गकुतुकमतिमुहूर्धारयन्नीशचित्तं तत्राप्येकत्रयुञ्जे मदनसरस्ये सुन्दरे मन्दहासे तत्रालीनन्तु चेतः परमसुखचिदद्वैतरूपे विदन्वन् अन्यन्नो चिन्तयेयं मुहुरितमुपारूढयोगो भवेयम् इत्थं त्वध्यानयोगे सुतस्तति पुनरणिमात्यष्टसंसिद्धयस्ताः दूरश्रुत्यादयोऽपि अहमहंसया सम्पदेयुर्मुरारे त्वत्सम्प्राप्तो विलम्बावहमखिलमिदं नात्रिये कामयेऽहं त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात् नारायणाखिलगुरो भगवन् नमस्ते श्रीहरये नमः लोकाः समस्ताः सुखिनो भवन्तु दशकं 96 त्वं हि ब्रह्मैव
महिमन्नक्षराणामगारः तारो मन्त्रेषु राज्ञां मनुरसि मुनिषु त्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनदेयो नागानामस्यनन्तः सुरसरिदपि च स्रोतसां विश्वमूर्ते ब्रह्मण्यानां बलिस्त्वं क्रतुषु च जपयज्ञोऽसि वीरेषु पार्थो भक्तानामुत्सवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वं नास्त्यन्तस्वद्विभूतेः विगतदतिशयं वस्तु सर्वं त्वमेव त्वं जीव त्वं प्रधानं यदिह भवदृते तन्न किञ्चित् प्रपञ्चे धर्मं वर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विकसति तनकैः सन्त्यजन्तो लभन्ते सत्ता स्फूर्तिप्रियत्वात्मकमखिलपदार्थेषु भिन्नेष्वभिन्नं निर्मूलं विश्वमूलं परममहमिति तद्विबोधं विशुद्धं ज्ञानं कर्मापि भक्तिहृदयमिह भवत्प्रापकं तत्र तावत् निर्विण्णानामशेषे विषय इह भवेत् ज्ञानयोगाधिकारः सक्तानां कर्मयोगः त्वयि विनिहितो ये तु नात्यन्तसक्ताः नाप्यत्यन्तं विरक्ताः त्वयि च धृतरसा भक्तियोगो ह्यमीषाम् ज्ञानं तद्भक्ततां वा लघुसुकृतवशान् मर्त्यलोके लभन्ते तस्मात् तत्रैव जन्म स्पृहयति भगवन् नागो नारगो वा आविष्टं मां तु दैवात् भवजलनिधि बोधायिते मर्त्यदेहे त्वं कृत्वा कर्णधारं कुरुमनुगुणवादायितस्तारयेथाः अव्यक्तं मार्गयन्तः श्रुतिभिरभिनयैः केवलज्ञानलुब्धाः विद्यन्ते देवदेतिं बहुतरजनुषामन्त एवाप्नुवन्ति दूरस्थः कर्मयोगो विजपरमफले नन्वयं भक्तियोगः स्वामूलादेव हृद्य स्वरितमयि भवत् प्रापको वर्धतां मे ज्ञानायैवादियत्नं मुनिरपवदते ब्रह्मतत्त्वं सुशृण्वन् गाढं त्वत्पादभक्तिं शरणमयति यः तस्य मुक्तिर्कराग्रे त्वध्यानेऽपीह तुल्या पुनरसुकरता चित्तचाञ्चल्यहेतोः अभ्यासादाशु शक्यं तदपि वचयितुं त्वत्कृपा चारुदाभ्याम् निर्विण्विषमतमे त्वत्कथादौ च गाढं जातश्रद्धोऽपि कामानयि भुवनपते नैव शक्नोमि हातुं तद्भूयो निश्चयेन त्वयि निहितमना दोषबुद्ध्या भजस्तान् पुष्णीयां भक्तिमेव त्वयि हृदयगते मंशुनङ्क्ष्यन्ति सङ्गाः कश्चित् क्लेशार्जितार्थक्षयविमलमतिर्नुद्यमानो जनौघैः प्रागेव प्राह विप्रो न खलु मम जनः कालकर्मग्रहा चेतो मे दुःखहेतुः तदिह गुणगणं भावयत् सर्वकार्येति उक्त्वा शान्तो गतस्त्वां मम च कुरु विभो तादृशीं चित्तशान्तिम् कैलः प्रागुर्वशीं प्रत्यतिविवशमनाः देवमानश्चिरं तां गाढं निर्विद्य भूयो युवति सुखमिदं क्षुद्रमेवेति गायन् त्वद्भक्तिं प्राप्य पूर्णसुखतरमचरत्तद्वदुद्धूतसङ्गं भक्तोत्तंसं क्रियामां पवनपुरपते हस्त मेरुन्धिरोगान् नारायणाखिलगुरु भगवन् नमस्ते श्रीहरये नमः लोकाः समस्ताः सुखिनो भवन्तु। दशकं 97 त्रैगुण्यात् भिन्नरूपं भवति हि भुवने हीनमध्योत्तमं यद् ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं कर्मचाहारभेदाः स्वक्षेत्रत्वं निषेवादितु यदिह पुनः त्वत्परं तत्तु सर्वं प्राहुर्नैर्गुण्यनिष्ठं तदनुभजनतो मंशुसिद्धौ भवेयम्
त्वय्येव न्यस्तचित्तसुखमयि विचरन् सर्वचेष्टास्वदर्थं त्वद्भक्तैः सेव्यमानानपि चरितचरान् आश्रयन् पुण्यदेशान् तस्यो विप्रे मृगादेष्वपि च सममतिर्मुच्यमानावमानस्पर्धा सूर्यादिदोषः सततमखिलभूतेषु सम्पूजये त्वाम् त्वद्भावो यावदेषु पुरदिनविशदं तावदेवं शुभास्तिम् कुर्वन्नैगात्यबोधे यदिति विकसति त्वन्मयोऽहं तरेयम् त्वद्धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशः तस्मात् सर्वात्मनैव प्रदिश मम विभो भक्तिमार्गं मनोज्ञम् तञ्जैनं भक्तियोगं दृढयितुमयि मे साध्यमारोग्यमायुः दृष्ट्या तत्रापि सेव्यं तव चरणमहो शेषजायेव दुःखम् मार्कण्डेयो हि पूर्वं गणगनिगदितद्वादशाब्दायुरुच्चैः सेवित्वावत्सरं त्वां तव भटनिवहैः द्रावयामास मृत्युम् मार्कण्डेयश्चिरायुः स खलु पुनरपि त्वत्परः पुष्पभद्रातीरे निन्ये तपस्यन् अतुलसुखरतिः षट्सु मन्वन्तराणि देवेन्द्र सप्तमस्तं सुरयुवतिमरुन्मन्मथैर्मोहयिष्यन् योगोष्मप्लुष्यमाणैः न तु पुनरजगत्वचनं निर्जयेत् कः प्रीत्या नारायणाख्य स्वमथ नरसखः प्राप्तवानस्य पार्श्वं तुष्ट्या तोष्टूयमानः ततु विविधवरैः लोभितो नानुमेने द्रष्टुं मायां स्वकीयां किल पुनरवृणोद्भक्तितृप्तान्तरात्मा माया दुःखानभिज्ञः तदपि मृगयते नूनमाश्चर्यहेतोः याते त्वय्याशुवाताकुलजलदगनस्तोयपूर्णादिपूर्ण सप्तार्णो राशिमध्ये जगति सतु जले सम्भ्रमन् वर्षकोटिः तेनः प्रैक्षिष्टदूरे पटदलशयनं कञ्चिदाश्चर्यबालं त्वामेव श्यामलाङ्गं वदनसरसिजन्यस्तपादाङ्गुलीकम् दृष्ट्वा त्वां हृष्टरोमा त्वरितमभिगतः प्रष्टुकामो मुनीन्द्रः स्वाथेनान्तर्निविष्टः पुनरिह सकलं दृष्टवान् दिष्टपौघम् भूयोऽपि श्वासवातैः बहिरनुपतितो दीक्षितस्वद्कटाक्षैः मोदादाश्लेषु कामः त्वयि पिहिततनौ स्वाश्रमे प्राग्वदासीत् गौर्या सार्धं तदग्रे पुरविदधगतः त्वत्प्रियप्रेक्षणार्थी सिद्धानेवास्य दत्त्वा स्वयमयमजरा मृत्युदादीन् गतोऽभूत् एवं त्वत्सेवयैव स्मररिपुरपि सम्प्रीयते येन तस्मात् मूर्ते त्रय्यात्मकत्वं ननु सकलनियन्तेति सुव्यक्तमासीत् त्र्यंशेऽस्मिन् सत्यलोके विधिहरिपुरभिन्मन्दिराण्यूर्ध्वमूर्ध्वं तेभ्योऽप्यूर्ध्वं तु माया विकृतिनिरहितो भाति वैकुण्ठलोकः तत्तत्त्वं कारणां तस्यपि पशुपकुले शुद्धसत्त्वैकरूपे तच्चेत् ब्रह्मा त्वयात्मा भवनपुरपते पाहि मां सर्वरोगात् नारायणाखिल गुरो भगवन् नमस्ते श्रीहरये नमः लोकाः समस्ताः सुखिनो भवन्तु दशकं 98 നമസ്കാര ശ്ലോകങ്ങൾ നമസ്കാരം പണ്ണർവാ നമസ്കാരം പണ്ണുമ്പോ ഓരോ ശ്ലോകത്തിലും യസ്മിന്നേതദ്വിഭാതം യതയിദമഭവത്യേന ചേതം യയേതദ് യോസ്മാദുത്തീർണരൂപഃ ഖലു സകലമിദം ഭാസിതം യസ്യ ഭാസാ യോ വാചാം ദൂരെ പുനരപി മനസാം യസ്യ ദേവാ മുനീന്ദ്രാः नो विद्युस्तत्स्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते श्री गुरुवायुरप्पा चरणम् जन्मादो कर्म नाम गुणमिह गुणदोषादिकं वानयस्मिन्
शोकानामोदये यः स्वयमनुभजते तानि मायानुसारिणी विभ्रश्चीररूपोऽपि च बहुतररूपोपभास्यत्पुदात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते श्रीगुरुवायूरप्पा शरणम् नोतिर्यञ्जन्नमर्त्यं न च सुरमसुरं न स्त्रियं नो पुमांसं न द्रव्यं कर्मजातिं गुणमपि सततद्वापि ते रूपमाहुः चित्तं यज्ञान्निषेधे सति निगमशतैः लक्षणावृत्तिस्तत् कृत्रेणावेद्यमानं परमसुखमयं भाति तस्मै नमस्ते श्रीगुरुवायूरप्पा शरणम् मायायां बिम्बितस्त्वं सृजसि महदहङ्कार तन्मात्रभेदैः भूतग्रामेत्याद्यैरपि सकलजगत्स्वप्नसङ्कल्पकल्पं भूयः सर्वं कमठ इव पदान्यात्मना कालशक्त्या गम्भीरे जायमाने तमसि निरोभासि तस्मै नमस्ते श्रीगुरुवायूरप्पा शरणम् शब्द ब्रह्मेति कर्मेत्यनुरिति भगवन् कालयेत्यालभन्ति स्वामेकं विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानं वेदान्तैर्यत्तु गीतं पुरुषपरचिदात्माभिधं तत्तु तत्त्वं प्रेक्षामात्रेण मूल प्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते श्रीगुरुवायूरप्पा शरणम् सत्त्वेनासक्तया वा न च खलु सतसत्त्वेन निर्वाच्य रूपा तस्येया सा भवेद्या गुणफणिमतिवद्विश्वदृश्यावभासम् विद्यात्वं चैव याता श्रुतिवचनलवैर्यत्कृपास्यन्तलाभे संसारारण्यसत्यस्तुटनपरशुतामेति तस्मै नमस्ते श्रीगुरुवायूरप्पा शरणम् भूषासु स्वर्णवद्वा जगति घटशरावादिके मृत्तिकावदे तत्त्वे सञ्चिन्त्यमाने स्फुरति तव तथुनाप्यद्वितीयं वपुस्ते स्वप्नद्रष्टो प्रबोधे तिमिरलय विधौ जीर्णरज्जोश्चयत्वदे विद्यालाभे तथैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते श्रीगुरुवायूरप्पा शरणम् यद्भीत्योदेति सूर्यो दहति च दहनो वाति वायुस्तथान्ये यद्भीताः पद्मजात्या पुनरुचितबलीनाहरन्तेऽनुकालम् येनैवारोपिताः प्राक् निजपदमपि ते चाविचारश्च पश्चात् तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्ण कुर्मः प्रणामम् श्रीगुरुवायूरप्पा शरणम् त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्र्यक्षरस्यैकवाक्यं त्रिशीनामैक्यरूपं त्रिभिरपि निगमैः यमानस्वरूपं तिस्रोऽवस्थाविदन्तं त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वं त्रैकान्ये भेदहीनं त्रिभिरहमनिशं योगभेदैर्भजे त्वां सत्यं शुद्धं विशुद्धं जयति तव वपुः नित्यमुक्तं निरीहं निर्द्वन्द्वं निर्विकारं निखिलगुणगणव्यञ्जनाधारभूतं निर्मूलं निर्मलं तन्निरवधि महिमोल्लासि निर्लीनमन्तः निस्सङ्गानां प्रीणां निरुपम परमानन्दसान्द्रप्रकाशम् दुर्वारं द्वादशारं त्रिशतपरिनिलषष्टिपर्वाभिवेदं सम्भ्राम्य क्रूरवेगं क्षणमनुजगदाच्छिद्य सन्धावमानं चक्रं ते कालरूपं यथयतु न तु मां त्वत्पदैकावलम्बं विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौघात् नारायणाखिल गुरु भगवन् नमस्ते श्रीहरये नमः लोकाः समस्ताः सुखिनो भवन्तु। दशकं 99 विष्णोर्वीर्याणि गोवां कथयतु धरणेः कस्तरेणोन्निमीते यस्यैवाङ्घ्रित्रयेण
जगदभिमितं मोदते पूर्णसम्पत् योऽसौ विश्वानि धत्ते प्रियमिह परमं धाम तस्यापि यायां तद्भक्ता यत्र माद्यमृतरसमरन्दस्य प्रवाहः आद्यायाशेषकर्त्रे प्रतिनिधिष नवीनाय भर्त्रे विभूतेः भक्तात्मा विष्णवे यः प्रतिशति हविरादीनि यज्ञार्चनादौ कृष्णाद्यं जन्मयो वा महदिह महतो वर्णयेत्सोऽयमेव प्रीतः पूर्णो यशोभिः त्वरितमपि सरे प्राप्य अन्ते पदं ते हे स्तोतारः कवीन्द्राः तमिह खलु यथा चेतयध्वे तथैव व्यक्तं वेदस्य सारं प्रणुवत जननोपातरीला कथाभिः जानन्दश्चास्य नामान्यखिलसुखकराणीति सङ्कीर्तय त्वम् हे विष्णो कीर्तनाद्यै तव खलु महतः तत्त्वबोधं भजेयम् विष्णोः कर्माणि सम्पश्यत मनसि सदा यैष धर्मानबध्नाद ज्ञानीन्द्रस्यैष भृत्यः प्रियसखैव च व्यातनोऽध्येमकारी ईक्षन्ते योगसिद्धाः परपदमनिशं यस्य सम्यक् प्रकाशम् विप्रेन्द्रा जागरूकाः कृतबहुनुतयो यच्च निर्भासयन्ते नो जातो जायमानोऽपि च समधिगतः त्वन्महिम्नोऽवसानम् देव श्रेयांसि विद्वान् प्रतिमुहुरपि ते नाम शंसामि विष्णो तं त्वां संस्तौमि नानाविधनुतिवचनैः अस्य लोकत्रयस्यापि ऊर्ध्वं विभ्राजमाने विरचितवसतिं तत्र वैकुण्ठलोके आपसृष्ट्यादिजन्याः प्रथममयि विभो गर्भदेशे दधुस्त्वां